श्री दत्तात्रेय स्तोत्रम् श्री गणेशाय नमः श्री सरस्वत्यै नमः श्री गुरुभ्यो नमः। ओम अस्य श्री दत्तात्रेय स्तोत्र मंत्रस्य नारद ऋषिः दत्तात्रेयो देवता अनुष्टुप् छन्दः सकल कामना सिद्ध्यर्थं जपे विनियोगः। नारद उवाच अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापै प्रमुच्यते। मुण्डनं कौपीनं भस्मं योगपट्टं च धारयन् शैली शृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कन्थादो पञ्च आधारी कण्ठमालां च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वर स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः नित्यस्नानं प्रकृते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते भक्तानां वरदो नित्यं सदेवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता पुष्पमालाधरो देवो सहदेवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधर प्रभु सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। इति श्रीनारदोक्तं श्रीदत्तात्रेयस्तोत्रं सम्पूर्णम्।